नमः सर्वेभ्यः। संस्कृतक्षेत्रे भवतां सर्वेषामपि स्वागतम्। मम नाम शिल्पा। अहं राष्ट्रीयसंस्कृतविश्वविद्यालये पठन्ती अस्मि। अस्मासु सर्वेषु अपि अहङ्कारः अवश्यं भवत्येव। कदाचित् वयम् अहङ्कारेण भाषणमपि कुर्मः। अहङ्कारेण यदि भाषणं कुर्मः तर्हि किं फलं प्राप्यते इति सन्देहः स्यात् खलु। तस्मिन्नेव विषये अद्य वयम् एकां कथां पठामः। एकस्मिन् वने एकः गजः निवसति स्म। सः गजः अतीव विशालः बलवान् च आसीत्। सर्वे जन्तवः तं दृष्ट्वा भयेन दूरे तिष्ठन्ति स्म। परं तत्र एकः मर्कटः अपि आसीत्। सः सर्वदा वृक्षे एव उपविशति स्म। सः गजस्य चलनं दृष्ट्वा हसति स्म। एकदा गजः सरोवरे जलं पिबन् आसीत्। तदा मर्कटः उक्तवान् यत् भोः, भवान् एव बलवान् इति चिन्तयति किल? यदि भवान् एव बलवान् तर्हि मां वृक्षात् अधः पातय। तदा गजः हसित्वा उक्तवान् यत् भोः, बलं भवन्तं पातयितुं नास्ति, केवलं सहायार्थम् एव अस्ति। कश्चन कालोत्तरं वायुः तीव्रतया आगतः। तदा वृक्षः कम्पमानः आसीत्। मर्कटः वृक्षे स्थातुं न शक्तवान्। अतः सः मर्कटः भूमौ पतितः। तस्मिन्नेव सन्दर्भे अयं गजः मर्कटस्य समीपे गत्वा मन्दहासेन वदति, पश्य मर्कट, अहं तु भवन्तं न पातितवान्। भवतः अहङ्कारः एव भवन्तं भूमौ पातितः। अहङ्कारः एव पतनस्य कारणम्। अतः अस्माभिः अहङ्कारेण कदापि न व्यवहरितव्यम्। धन्यवादः। अग्रिमवीडियो मध्ये वयं पुनः मिलामः। राम राम।